ॐ श्रीहरये नमः। अथ श्रीमन्नारायणीये सप्तदशं दशकं ध्रुवचरितं वर्णनम्। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति भर्तृरनादृता सा त्वामेव नित्यमगतिः शरणं गताभूत्। अङ्के पितुः सुरुचिपुत्रकम् उत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुस्सन्त्यजा खलु भवद्विमुखैरसूया। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस। आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते। ताते विषण्णहृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत् करुणार्द्रचेताः। त्वद्रूपछिद्रसनिलीनमतेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः। त्वद्दर्शनप्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तथादरेण। तावत् विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम्। इत्यूचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः। रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः। यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनूक्त्या शान्त्या प्रसन्नहृदयात् धनदादुपेतात् त्वद्भक्तिमेव सुदृढाम् अवृणोन्महात्मा। अन्ते भवत्पुरुषनीतविमानयातः मात्रा समं ध्रुवपदे मुदितोऽयमास्ते। एवं स्वभृत्यजनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौघान्। ॐ श्रीहरये नमः। अथ श्रीमन्नारायणीये सप्तदशं दशकं समाप्तम्।